గోవింద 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 గోవింద. పవిత్రి ప్రాణానాయమ్య. ఒకసారి ముక్కు మూసుకోండి. ఓం భోహ వం భవ వం సవః వం మహః వం జనః వం తపః ఓకం సంజమోం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్మాపోచ్యోతిరసః బ్రహ్మ భూర్భువస్య పరం. వదిలేయండి. శ్రీ గోవింద గోవింద గోవిందాయ నమః. మహావిష్ణోః ఆజ్ఞయ ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయపరార్థే శ్రీ శ్వేతవరాహ కల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భరతవర్షే భరతఖండే మేరోః దక్షిణదిగ్భాగే శ్రీరంగస్య ఉత్తరప్రదేశే కృష్ణా కావేరీ మధ్యదేశే భగవతాలయే భగవత్సన్నిధౌ ఆదివరాహక్షేత్రే తిరుసుఖగ్రామే పద్మావతి నాయిక్యాః సన్నిధౌ భగవత్ భాగవత ఆచార్య సన్నిధౌ అస్మిన్ వర్తమాన వ్యవహారిక చాంద్రమాణేన ప్రభవాది షష్ఠే సంవత్సరాణాం మధ్యే శ్రీ క్రోధినామ సంవత్సరే దక్షిణాయనే హేమంత్ ఋతౌ మార్గశిరమాసే కృష్ణపక్షే చవితిమ్యాం పుష్యమి నక్షత్ర యుక్త వాసరః వాసరస్తు సౌమ్యవాసరే శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ సకల విశేషేణ విశిష్టాయాం అస్యాం శుభతిథౌ శ్రీమాన్ గోత్రోద్భవస్య. మీ గోత్రము పేరు నక్షత్రం చెప్పుకోండి మనస్సులో. చెప్పండి. మమ కుటుంబస్య క్షేమః స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య అభివృద్ధి సిద్ధ్యర్థం ధర్మార్థ కామమోక్ష చతుర్విధ ఫలపురుషార్థ సిద్ధ్యర్థం మమ గృహే సర్వమంగళ కార్యాణి అనుకూల సిద్ధ్యర్థం మమ గృహే సర్వగ్రహ దోష నివారణ సిద్ధ్యర్థం మమ గృహే సకల విషహరణ నివారణ సిద్ధ్యర్థం సకల సంపత్కర సిద్ధ్యర్థం సకల విద్యా ప్రాప్తి సిద్ధ్యర్థం శ్రీ మహాలక్ష్మ్యాః అనుగ్రహేణ శాంతి కళ్యాణ మహోత్సవం ఆచార్య ముఖేన కరిష్యే. ప్రథమతః నిర్విఘ్న పరసమాప్తి అవాప్తి సిద్ధ్యర్థం విశ్వక్సేన ఆరాధనం కరిష్యే. తతః స్థలసిద్ధ్యర్థం దేహసిద్ధ్యర్థం ఆత్మసిద్ధ్యర్థం ద్రవ్యసిద్ధ్యర్థం సిద్ధ్యర్థ సిద్ధ్యర్థం శుద్ధి పుణ్యాః వచనం కరిష్యే. అందరూ అమ్మవారిని ప్రార్థన చేయండి.
मानवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहिमा शुक्रेण देवदीद्यत् अग्ने क्रत्वा क्रतो गुम्रनु यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्या अन्देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सधमाद्येषु वयग्स्यामपतयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेने शिरोमयो भूः द्या वा पृथिवी पयसा पयोभिः ऋतावरी यज्ञिये मा पुनीतां बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः सम्भृतगं रसं सर्पगं सपूतमश्नाति स्वदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः सम्भृतगं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं पावमानी स्वस्त्ययनीः सुदुघाहि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीच्य यमो राजा अप्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। नः स्म वै पुरा अग्निः अपरशु वृक्नमित्यपरशु वृक्नं दहति तत् अस्मै प्रयोग इति प्रायोगः एव ऋषिः अस्वदयत् यत् अग्ने यानि कानि च इति समिधमिति समिधम् एति दधाति अपरशु वृक्नमित्यपरशु वृक्नम् एव अस्मै स्वदयति सर्वम् अस्मै स्वदते यः एवं वेद औदुम्बरीम् एति दधाति ऊर्क वै उदुम्बरः ऊर्जम् एव अस्मै अपीति दधाति प्रजापतिरिति प्रजापतिः अग्निम् असृजत तं सृष्टं रक्षागुंसि अजिघागुंसन् सः एतत् राक्षोघ्नमिति राक्षः घ्नम् अपश्यत् तेन वै सः रक्षागुंसि अपेति अहत यत् राक्षोघ्नमिति राक्षः घ्नम् भवति अग्ने एव तेन दधाति अश्वत्थः वै वनस्पतीनां सपत्नसाः इति सपत्नसाहः विजित्या इति विजित्यै वैकङ्कतीम् एति दधाति भाः एव अवेति रुन्धे शमीमयीमिति शमीमयीम् एति दधाति शान्त्यै सगंशितमिति संशितं मे ब्रह्म उदिति एषा बाहु इति अतिरम् इति उत्तमे इत्युत्तमे औदुम्बरी इति वाचयति ब्रह्मणा एव क्षत्रं समितिष्यति क्षत्रेण ब्रह्म तस्मात् ब्राह्मणः राजन्यवानिति राजन्यवान् अतीति अन्यं ब्राह्मणं तस्मात् राजन्यः ब्राह्मणवानिति ब्राह्मणवान् अतीति अन्यं राजन्यं मृत्युः वै एषः यत् अग्निः अमृतं हिरण्यं रुक्मम् अन्तरं प्रतीति मुञ्चते अमृतम् एव मृत्योः अन्तः धत्ते
एकविंशति निर्बाध इत्येकविंशति निर्बाधः भवति एकविंशतिरित्येकविंशतिः वै देवलोका इति देवलोकाः 12 मासाः 5 ऋतवः 3 इमे लोकाः असौ आदित्यः एकविंश इत्येकविंशः एतावन्तः वै देवलोका इति देवलोकाः तेभ्यः एव भ्रातृव्यम् अन्तः एते निर्बाधैरिति निबाधैः वै देवाः असुरान् निर्बाध इति निबाधे अकुर्वता तत् निर्बाधानामिति निबाधानां निर्बाधत्वमिति निर्बाधत्वं निर्बाधीति निबाधी भवति भ्रातृव्यान् एव निर्बाध इति निबाधे कुरुते सावित्र्या प्रतीति मुञ्चते प्रसूत्या इति प्रसूत्यैनक्तोषासा इति उत्तरयेत्युत्तरया अहोरात्राभ्यामित्यहः रात्राभ्याम् एव एनम् उदिति यच्छते देवाः अग्निं धारयन् द्रविणोदा इति द्रविणः दाः इति आह प्राणा इति प्राणाः वै देवाः द्रविणोदा इति द्रविणः दाः अहोरात्राभ्यामित्यहः रात्राभ्याम् एव एनम् उद्यत्येत्युत् यत्या प्राणैरिति प्राणैः दाधारा आसीनः प्रतीति मुञ्चते तस्मात् आसीनाः प्रजा इति प्राजाः प्रेति जायन्ते कृष्णाजिनमिति कृष्णा अजिनम् उत्तरमित्युत्तरम् तेजः हिरण्यम् ब्रह्म कृष्णाजिनमिति कृष्णा अजिनम् तेजसा च एव एनम् ब्रह्मणा च उभयतः परीति गृह्णाति षडुद्याममिति षट् उद्यामं शिक्यं भवति षट् वै ऋतवः ऋतुभिरित्यऋतुभिः एव एनम् उदिति यच्छते यत् द्वादशोद्याममिति द्वादश उद्यामं संवत्सरेणेति संवत्सरेण एव मौञ्जं भवति ऊर्क वै मुञ्जाः ऊर्जा एव एनं समिति अर्धयति सुपर्ण इति सुपर्णः असि गरुत्मान् इति अवेति ईक्षते रूपम् एव अस्य एतत् महिमानं याचष्ट इति वि आचष्टे दिवं गच्छा सुवः पता इति आह सुवर्गमिति सुवहागम् एव एनं लोकं गमयति समिद्ध इति समिद्धः अञ्जन् कृदरं मतीनां घृतम् अग्ने मधुमदिति मधुमत् पिन्वमानः वाजी वहन् वाजिनं जातवेद इति जातवेदः देवानां वक्षि प्रियम् एति सधस्थमिति सधस्थम् घृतेन अञ्जन् समिति अथः देवयानानिति देवयानान् प्रजानन्निति प्रजानन् वाजी अपीति एतु देवान् अन्निति त्वा सप्ते प्रदिश इति प्रादिशः सचन्ता स्वधामिति स्वधाम् अस्मै यजमानाय देहि ईड्यः च असि वन्द्यः च वाजिन् आशुः च असि मेध्यः च सप्ते अग्निः त्वा देवैः वसुभिरिति वसुभिः सजोषा इति सजोषा आह प्रीतं वह्निं वहतु जातवेदा इति जातवेदाः स्तीर्णं बर्हिः सुष्टरीमेति सुस्तरीम उषाणा उरु पृथु प्रथमानं पृथिव्यां देवेभिः युक्तम् अदितिः सजोषा इति सजोषा आह स्योनं कृण्वाना सुविते दधातु एताः ऊवः सुभगा इति सुभगाः विश्वरूपा इति विश्वरूपाः वीति पक्षोभिरिति पक्षःभिः श्रयमानाः उदिति आतैः श्रयमानाः उदिति आतैः विश्वाः सतीः कवशः शुम्भमाना द्वारः देवीः सुप्रायना इति सुप्रायनाः भवन्तु अन्तरा मित्रावरुणेति मित्रावरुणा चरन्ति इति मुखं यज्ञानाम् अभीति संविधाने इति संविधाने उषासा वा सुहिरण्ये इति सुहिरण्ये सुशिल्पे इति सुशिल्पे ऋतस्य योनौ इह सादयामि प्रथमा वाम्
सरथिनेति सारथिना सुवर्णेति सुवर्णा देवौ पश्यन्तौ भुवनानि विश्वा अपि प्रयं चोदना वा विमाना होतारा ज्योतिः प्रदिशेति दिशा दिशन्ता आदित्यैः नः भारती पष्टो यज्ञं सरस्वती सह रुद्रैः नः आवीत् इडा उपहूतेद्युपहूता वसुभिरिति वसुभिः सजोषा इति सा जोषा आह यज्ञं नः देवीः अमृतेषु धत्ता त्वष्टा वीरं देवकाममिति देवाकामं जजाना त्वष्टुः अर्वा जायते आशुः अश्वः त्वष्टा इदं विश्वं भुवनं जजाना बहोः कर्तारम् इह यक्षीहोतः अश्वः घृतेन त्वन्या समक्त इति सम् अक्तः उपेति देवान् ऋतुष इत्युर्तुषः पाथः एतो वनस्पतिः देवलोकमिति देवलोकं प्रजानन्निति प्राजानन् अग्निना आहव्या सदितानि वक्षते प्रजापतेरिति प्रजापतेः तपसा वावृधानः सद्यः जातः दधिषे यज्ञम् अग्ने स्वाहा कृतेनेति स्वाहा कृतेन हविषा पुरोगा इति पुरः गाः याहि साध्या हविः अदन्तु देवाः विष्णुमुखा इति विष्णुमुखाः वै देवाः छन्दोभिरिति छन्दःभिः इमान् लोकान् अनपजय्यमित्यनपजय्यं भीति अजयन् यत् विष्णुक्रमानिति विष्णुक्रमान् क्रमते विष्णुः एव भूत्वा यजमानः छन्दोभिरिति छन्दःभिः इमान् लोकान् अनपजय्यमित्यनपजय्यम् अभीति जयति विष्णोः क्रमः असि अभिमातिहेत्यभिमाति हा इति आह गायत्री वै पृथिवी त्रैष्टुभम् अन्तरिक्षं जागति द्यौः आनुष्टुभिरित्यानुस्तुभिः दिशः छन्दोभिरिति छन्दःभिः एव इमान् लोकान् यथा पूर्वमिति यथा पूर्वम् अभीति जयते प्रजापतिरिति प्रजापतिः अग्निम् असृजता सह अस्मात् सृष्टः पराङ् ऐत् तम् एतया अन्विति ऐत् अक्रन्दत् इति तया वै सह अग्नेः प्रियं धाम अवेति अरुन्धा यत् एताम् अन्वाहेत्यनु आह अग्नेः एव एतया प्रियं धाम अवेति रुन्धे ईश्वरः वै एषः पराङ् प्रदघ इति प्रादघः यः विष्णुक्रमानिति विष्णुक्रमान् क्रमते चतस्रभिरिति चतस्रभिः एति वर्तते चत्वारि छन्दागंसि खलु मयि अग्नेः प्रिया तनूः प्रियाम् एव अस्या तनुवम् अभीति पर्यावर्तत इति परि आवर्तते दक्षिणा पर्यावर्तत इति परि आवर्तते स्वम् एव वीर्यम् अन्विति पर्यावर्तत इति परि आवर्तते तस्मात् दक्षिणः अर्धः आत्मनः वीर्यावत्तर इति वीर्यावत् तरः अथो इति आदित्यस्य एव आवृतमित्य आवृतम् अन्विति पर्यावर्तत इति परि आवर्तते शुनश्शेपम् आजीगर्तिं वरुणः अगृह्णात् सः एतां वारुणीम् अपश्यत् तया वै सः आत्मानं वरुणपाशादिति वरुणपाशात् अमुञ्चत् वरुणः वै एतं गृह्णाति यः उखां प्रतिमुञ्चत इति प्रतिमुञ्चते उदिति उत्तममित्युत्तमं वरुणपाशम् अस्मत् इति आह आत्मानम् एव एतया वरुणपाशादिति वरुणपाशात् मुञ्चति एति त्वा आहारुषम् इति आह एति हि एनं हरति ध्रुवः तिष्ठ अविचाचलित्यविचाचलिः इति आह प्रतिष्ठित्या इति प्रतिस्थित्यै विषः त्वा सर्वा आह वाञ्छन्तु इति आह विषा एव एनं समिति अर्धयति अस्मिन् राष्ट्रम् अधीति श्रया इति आह राष्ट्रम् एव अस्मिन् ध्रुवम् अकः यं कामयेत राष्ट्रं स्यात् इति तं मनसा ध्यायेत् राष्ट्रम् एव भवति अग्रे बृहन् उषसाम् ऊर्ध्वः अस्तात् इति आह
अग्रम् एव एनं समानानां करोति निर्जग्मिवानिति निः जग्मिवान् तमसः इति आह तमः एव अस्मात् अपेति हन्ति ज्योतिषा एति अगात् इति आह ज्योतिः एव अस्मिन् दधाति चतस्रभिरिति चतस्रभिः साधयति चत्वारि छन्दागंसि छन्दोभिरिति छन्दःभिः एव अतिच्छन्दसेत्यति छन्दसा उत्तमयेत्युत्तमया वर्ष्मा वै एषा छन्दसा यत् अतिच्छन्दा इत्यति छन्दाः वर्ष्मा एव एनं समानानां करोति सद्वतीति सत्वती भवति सत्वमिति सत् त्वम् एव एनं गमयति वात्सप्रेणेति वात्सप्रेण उपेति तिष्ठते एतेन वै वत्सप्रीरिति वत्सप्रीः भालन्दनः अग्नेः प्रियं धाम अवेति अरुन्ध अग्नेः एव एतेन प्रियं धाम अवेति रुन्धे ईश्वरः वै एषः पराङ् प्रदघ इति प्रदघः यः विष्णुक्रमानिति विष्णुक्रमान् क्रमते चतस्रभिरिति चतस्रभिः एति वर्तते चत्वारि छन्दागंसि चतस्रभिरिति चतस्रभिः एति वर्तते चत्वारि छन्दागंसि छन्दोभिरिति छन्दःभिः देवस्य त्वा सभितुः प्रासावेश्विनोर्बाहुभ्याम् पोष्णोहस्ताभ्याम् आददेनार्यसेदमहाज्ञारक्षसो ग्रीवा अपे गृन्दामि यवोऽसि यवयास्मद्वेषो यवयारातिः दिवे त्वान्तरिक्षाय त्वा पृथिव्यै त्वा शुन्धन्तां लोकाप्यत्रिषदनाप्यत्रिषद नमसे अग्रे नेरसि स्वावेशवन्नतॄणामेतस्य वित्ता दधित्वा स्थास्यते देवस्त्वाः सभिता मध्वा नक्त्वसुपि पलाभ्यस्तोष देभ्यः दिवमग्रेणास्पृक्ष आन्तरिक्षं मध्येन पृथिवीमुपारेण दृग्नेः याते धामान्युष्मसि गमध्ये यत्र गावो भूरि शृङ्गा अयासाः अत्राहैतदोर्गायस्य विष्णोः परमं पदमवभारि भूरे ब्रह्मवने त्वा क्षत्रवने रायस्पोषवने पर्योहामि ब्रह्मदृग्गः क्षत्रं दृग्ग आयुर्दृग्गः प्रजां दृग्गः विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदज्ञं सदा पश्यन्ति सूरयः दिवे चक्षुराततं परिवेरसि परे त्वा देवेर्विशोः ययन्तां परे मयि यजमानग्रायो मनुष्याः नाम दिवसोनुरस्येषते पृथिव्यां लोक आरण्यस्ते पशुः उपावेरस्युपादेवान् देवेर्विषप्रागोरुसजोवन्नेतमान् देवत्वष्टर्वसोरमहव्यादेः स्वदन्ताम् देवादेरमध्वं बृहस्पते धारयावसोने ऋतस्य त्वा देवः विःपायेन प्रते मुञ्चामि दर्शान् मानुषः देवस्य त्वा सवितुः प्रासावेश्विनोर्बाहुभ्यां पोष्णाहस्ताभ्याम्
अग्ने सोमाभ्यां त्वाजुष्टं प्रोक्षामि अपां पेरुरस्यापो देवे सदन्तो स्वात्सं चित्सद्देव हविः सन्ते प्राणो वातेन गच्छताग्नसमङ्गानि यजत्रैः संयजमान आशिषा घृतेनाक्तौ पसुन्त्राय धाग्न एवादियजमाने प्रियन्दा आविशा पुरोरन्तरिक्षात् सजोर्देवेन वादेन अस्य हविषत्मना यजसमस्य तन्वा भवा वर्षो वर्षे यसि यज्ञपादिन्धाः स्वाहा देवेभ्यो देवेभ्यः स्वाहा माहिर्भोर्मा प्रदागुः नमस्त आदानानर्वाप्रेहि घृतस्य कुल्या उपाऋतस्य पद्या उपा देवेरापशुद्धा वोढ्वग्न सुपारिविष्टा देवेषु सुपारिविष्टा भयं पारिवेष्टारो भूयास्मा वाचं ते शुन्धामि प्राणं ते शुन्धामि चक्षुस्ते शुन्धामि श्रोत्रं ते शुन्धामि नाभिं ते शुन्धामि मेढ्रं ते शुन्धामि वायुं ते शुन्धामि चरित्राग्नस्ते शुन्धामि मनस्त आप्यायतां वाक्त आप्यायतां प्राणस्त आप्यायतां चक्षुस्त आप्यायताग्नश्रोत्रं त आप्यायताम् यत्ते क्रोरं यदा स्थितं तत्त आप्यायतां तत्ते निष्ट्यायतां तत्ते शुध्यतु समहोभ्यः ओषधेत्राय स्वस्वधिते मैनज्ञहिज्ञसेः रक्षसां भागोऽस्निरस्तज्ञरक्षाः इदमहज्ञरक्षोऽभितिष्ठामेदमहज्ञरक्षो वा बाधे इदमहज्ञतमो वयम् देवस्य त्वा सवितुः प्रसावेश्विनोर्बाहुभ्यां पोष्णो हस्ताभ्याम् अग्निशोमाभ्यां त्वाजुष्टं प्रोक्षामि अपां पेरुरस्यापो देवे सन्तु देवस्य त्वा सवितुः प्रसावेश्विनोर्बाहुभ्यां पोष्णो हस्ताभ्याम् अग्निशोमाभ्यां त्वाजुष्टन्यो नज्जिमे अभ्यस्तौषधेभ्यः प्रोक्षाम्यनु त्वा माता मन्यता मनो पिता नो भ्राता सगर्भो नु सखासयोध्यः अग्निशोमाभ्यां त्वाजुष्टं प्रोक्षामि अपां पेरुरस्यापो देवे सदन्तो स्वात्वञ्चित्सद्देव हविः सन्ते प्राणो वातेन गच्छताग्नसमङ्गानि यजत्रैः संयजमान आशिषाः घृतेनाक्तो पसुन्त्राय धाग्नरेवति यजमाने प्रियन्दा आविशा पुरोरन्तरिक्षात् सजोर्देवेन वादेन अस्य हविषत्मना यजसमस्य तन्वा भवा वर्षो वर्षे यसि यज्ञपाद्यन्धाः
स्वाहा देवेभ्यो देवेभ्यः स्वाहा माहिर्भोर्मा प्रदागुः नमस्तादानानर्वा प्रेहि घृतस्य गुल्या उपहृतस्य पथ्या उपा देवीरापशुद्धा वोढ्भग्नस्वपारिविष्टा देवेषु स्वपारिविष्टा वयं पारिवेष्टारो भूयास्मान् वाचन्ते शुन्धामि प्राणन्ते शुन्धामि चक्षुस्ते शुन्धामि श्रोत्रन्ते शुन्धामि नाभिन्ते शुन्धामि मेढ्रन्ते शुन्धामि पायुन्ते शुन्धामि चरित्राग्नस्ते शुन्धामि मनस्त आप्यायतां वाक्त आप्यायतां प्राणस्त आप्यायतां चक्षुस्त आप्यायताग्नश्रोत्रन्त आप्यायताम् यत्क्रोरं यदास्थितं तत्त आप्यायतां तत्ते निष्ट्यायतां तत्ते शुद्ध्यदोषमहोभ्यः ओषधेत्राय स्वस्वधिते मैनग्नहिग्नसिः रक्षसां भागोऽसि निरस्तग्नरक्षाः इदमहज्ञरक्षोभिदिष्टामिदमहज्ञरक्षो वा बाधे इदमहज्ञतमो वयम् अग्ने भरन्दयमसि राजन्दमध्वराणां गोपामृतस्य दिदिव्यं वर्धमानज्ञस्वेदमे स नः पितेवासो न वेग्ने सोपायन भवा स च स्वानस्वस्तये अग्ने त्वन्नो अन्दाम उत त्राता शिवो भावारोध्यः वसोरग्निर्वसोश्रवा अच्छा नक्षेद्यमत्तामग्निरयिन्दाः सन्त्वासो तिष्ठति दिवः सुम्नाय नो नमीमहे सखिभ्यः स नो बोधिश्रुधी हवामुरुष्याणो अगायतः सामस्मात् समुद्रं गच्छ स्वाहा देवज्ञसावितारं गच्छ स्वाहा अन्तरिक्षं गच्छ स्वाहा मित्रवरुणो गच्छ स्वाहा अहोरात्रे गच्छ स्वाहा छन्दाग्नेऽसि गच्छ स्वाहा द्यावा पृथिवे गच्छ स्वाहा सोमं गच्छ स्वाहा यज्ञं गच्छ स्वाहा नभो दिव्यं गच्छ स्वाहा अग्निं वैश्वानरं गच्छ स्वाहा मनो मेहार्द्यच्छा दिवं ते धूमो गच्छ त्वन्तरिक्षं ज्योतिः पृथिवीं भस्मना प्रणस्वाहा मापो मौषाधिर्हिग्नसेर्दाम्नो दाम्नो राजज्ञस्ततो वर्णनो मुञ्चा यदाहुरग्न्या इति वरुणेति शपामहे ततो वर्णनो मुञ्चा सुमित्रिया न आप ओषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु अस्मान् वेष्टियं च वयं विष्मः इदमापः प्रवाहत यत्किञ्च दुरितं मयि यद्वाहमपि दुद्रोह यद्वा शेप उतानृतम् हविष्मादेरिमा आपो हविष्मां आविवासति हविष्मान् देव अध्वरो हविष्मां अस्तु सूर्याः अग्निर्वोपन्नगृहस्य सदसि साधयामि
इन्द्राग्न्योर्भागधेये स्थमित्रावरुणयोत् भागधेये स्थविश्वेषा देवानां भागधेये स्था अमौर्य उपसौर्ययाभर्वासौर्यः सह भानो हिन्वन्तध्वरम् हृदय त्वा मनसे त्वा दिवे त्वा सूर्याय त्वा ऊर्ध्वा अध्वरं दिवि देवेषु होत्र यच्छा सोमाराजन् विश्वास्त्वं प्रजा उपावरोह विश्वास्त्वां प्रजा उपावरोहन्तो शृणोत्वग्न्यः समेदाहवं शृण्वन्तापो धिषणाच्च देवीः गोदाग्रावाणो विदुषो न यज्ञज्ञ शृणोतो देवः साविताहवं मे स्वाहा देवेरापो अपान्नपाद्यो वा ऊर्मिर्ह विश्याः इन्द्रियावान्मदिन्द्रमहां तन्देवेभ्यो देवत्रादादशुक्रपेभ्यः येषां भागस्थस्वाहा कार्षेरस्य त्वाक्षत्या उन्नयामि समापो अद्भिरत्मदसमोषधिभिरोषधीः यमग्नपृत्समत्यमपामाजेषु यञ्जुनाः शयन्ता शश्वतिरिषः स्वाहा देवस्य त्वा सवितुः सवेश्विनोर्बाहुभ्यां पोष्णो हस्ताभ्याम् ज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयोपसीय आयतं भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानातपग्स्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
नर्वा प्रेहि घृतस्य कुल्या उप ऋतस्य पद्या उप देवेरापशुद्धावोढ्वग्न सुपारिविष्टा देवेषु सुपारिविष्टा वयं पारिवेष्टारो भूयास्मान् वाचं ते शुन्धामि प्राणं ते शुन्धामि चक्षुस्ते शुन्धामि श्रोत्रं ते शुन्धामि नाभिं ते शुन्धामि मेढ्रं ते शुन्धामि पायुं ते शुन्धामि चरित्राग्रस्ते शुन्धामि मनस्ताप्यायतां वाक्ताप्यायतां प्राणस्ताप्यायत चक्षुस्ताप्यायताग्नश्रोत्रं ताप्यायतां ते क्रोरं यदा स्थितं तत्ताप्यायतां तत्ते निष्ट्यायत तत्ते शुद्ध्यतु समहोभ्यः ओषधेत्राय स्वस्वधेते मैनग्नहिग्नसेः रक्षसां भागोऽसि निरस्तग्नो रक्षः इदमहग्नरक्षोऽभितिष्ठामिदमहग्नरक्षो वा बाधे इदमहग्नरक्षोः दमन्तमो नयामि घृतेन द्यावा पृथिवी प्रोण्वाधां वायो वेस्तोकानां जुषाणो अग्निराज्यस्य वेतु स्वाहा स्वाहा कृते ऊर्ध्वनाभसं मारुतं गच्छतं सन्ते मनो मनसा सम्प्राणप्राणेन गच्छताम् एलस्यग्नस्त्वाहा श्रेणात्वापस्त्वा समर्णन् पातस्य त्वाध्राज्येः पोष्णारग्नह्या ऊष्मणो यथिषत् प्रयोदन्वेषाः घृतं घृतपावाणः पिबतवसाहं वसापावाणः पिबताम् अन्तरिक्षस्य हविरसि स्वाहा दिश प्रदिश आदिशोः विदिश उद्दिशोः दिग्भ्यः स्वाहा ऐन्द्रः प्राणो अङ्गे अङ्गे निधीत ऐन्द्रवोदानो अङ्गे अङ्गे निधीधे देवत्वष्टर्भोरिते सज्ञसा मे दोषलक्ष्मा यद्यशो रूपं भवाति देवत्रायन्तमवसे सखायो नु त्वा माता पितरो मदन्तु इदं विष्णुर्विचक्रमे त्रेधानि दधे पदं समोढमस्य पागुं सुरे ॐ पूर्णाहुतिमुत्माञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अतो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा ఇన్నిరాసులవునికి ఇంటి చెలువపు రాశి ఇన్నిరాసులవునికి ఇంటి చెలువపు రాశి కన్నెని రాశి కూటమి గలిగిన రాశి ఇన్నిరాసులవునికి ఇంటి చెలువపు రాశి కన్నెని రాశి కూటమి గలిగిన రాశి
బొమ్మవిండ్లు గల కాంతకును ధనురాశి నెలయో మీనాక్షికి నీ మీనరాశి కలికి బొమ్మవిండ్లు గల కాంతకును ధనురాశి నెలయో మీనాక్షికి నీ మీనరాశి కులుకు కుచ కుంభముల కొమ్మకును కుంభరాశి చెలగు హరి మధ్యకును సింహరాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి చిన్ని మకరాంతపు పై ఎద చేడకు మకర రాశి కన్నె పాయపు సతికి కన్నె రాశి చిన్ని మకరాంతపు పై ఎద చేడకు మకర రాశి కన్నె పాయపు సతికి కన్నె రాశి వన్నెమై పైడి తుల దూగు వనితకు తులారాశి తిన్నని వాడి గోళ్ళ సతికి వృశ్చక రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి వృషభరాశి గామిడి గుట్టు మాటల సతి కర్కాటక రాశి ఆముకొను నొరపుల మెరయు అతివకు వృషభరాశి గామిడి గుట్టు మాటల సతి కర్కాటక రాశి కోమల పూచి గురుమోవి